ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। तत्र बहुव्रीहि समासप्रकरणे वयं भवामः। पुंवद्भावप्रकरणस्य निषेधप्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्र गतपाठे तावत् तद्धितनिमित्तस्य च वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रं पठितम्। अस्य सूत्रस्य अवशिष्टः विचारः सर्वोऽपि अस्माभिः कृतः। तत्र प्रत्युदाहरणानि दृष्टानि। तत्र वृद्धि शब्देन एव तत्र वृद्धिः विहिता भवति यत्र तस्य एव तत्र पुंवद्भावस्य निषेधः भवति। अतः तावद्भार्यः इत्यत्र तु पुंवद्भावः न भवति, रक्तार्थे एव भवति इति कृत्वा रक्तार्थे तद्धिते परतः पुंवद्भावः न भवति इति कृत्वा पुंवद्भावनिषेधः न भवति इति कृत्वा काषायी कन्था यस्य सः काषायकन्थः इति उदाहरणं दृष्टम्। अपि च विकारार्थकः प्रत्ययः तद्धितः यदि भवति तदा अपि पुंवद्भावस्य निषेधः न भवति, अपि तु पुंवद्भावः भवत्येव। अतः हैमीमुद्रिका यस्य सः हैममुद्रिकः इति उदाहरणं पठितम्। ततः तत्र कश्चन सिद्धान्तः विशिष्टः पठितः। नाम वृद्धिशब्दं वृद्धिं प्रति फलोपधानाभावात् तत्र वैयाकरणी भार्या यस्य सः वैयाकरणभार्यः इत्यादिषु तु पुंवत्वं भवत्येव। अपि च सौवश्वी भार्या यस्य सः सौवश्वभार्यः इत्यादयः प्रयोगाः तु भवन्ति एव इति अस्माभिः तत्र युक्त्या साधितम्। इदानीं पुंवद्भावस्य निषेधप्रकरणे एव तत्र अग्रिमं सूत्रं पठ्यते। अग्रिमं सूत्रं भवति स्वाङ्गाच्चेतः इति। तत्र सूत्रस्य पदच्छेदः भवति स्वाङ्गात्, स्वस्य अङ्गं स्वाङ्गं, तस्मात् स्वाङ्गात्। द्वितीयं पदं भवति च इति। तृतीयं पदं भवति ईतः इति। तत्र ईतः इति यत् पदं वर्तते तस्मिन् पदे षष्ठीविभक्तेः एकवचनं भवति, तपरकरणं वर्तते तत्र किल। स्वाङ्गाच्च ईतः। तत्र सत्यं व्याख्यात्रा उच्यते, पश्यन्तु। च ईतः इति छेदः, नाम च ईतः इत्येवं रूपेण प्रकृते पदच्छेदः ज्ञातव्यः इत्यर्थः। अतः तत्र चेतः इति चेतस् शब्दस्य नपुंसकलिङ्गस्य प्रथमाविभक्तेः एकवचनं तु अत्र नास्ति, सः भ्रमः तु न कर्तव्यः। च ईतः इति प्रयोगः वर्तते, इति विच्छेदः ज्ञातव्यः। ईतः इत्यत्रापि ई इति दीर्घात् तपरकरणं वर्तते, अतः दीर्घकालिकस्य एव ई इति वर्णस्य ग्रहणं भविष्यति इति। तर्हि तदाह किमाह स्वाङ्गात् यः ईकारः इति मूले सूत्रार्थं पश्यन्तु। स्वाङ्गात् यः ईकारः तदन्ता स्त्री न पुंवत् इति। प्रकृते ई इत्यनेन तत्र ज्ञाः ई अपेक्षितः, ई विवक्षितः वर्तते। ज्ञाः ई अर्थात तदेव
ङीप् ङीष् ङीन् एतेषाम् ई इति अवशिष्यते खलु, सः विवक्षितः वर्तते। सामान्येन कदाचित् तत्र ई इति ज्ञाः सकाशात् एव लभ्यते इत्यपि न भवति खलु। तादृशम् उदाहरणं तु द्रष्टव्यम्। यद्यपि उदाहरणं तु भवति, यथा लक्ष्मीः। लक्ष्मी इत्यत्र यः ईकारः अस्ति सः ज्ञाः सकाशात् न लब्धः। ज्ञाः सकाशात् नाम ङीप् ङीन् ङीष् इत्यादीनां सकाशात् सः ई न लब्धः वर्तते। तत्र औणादिकः लक्ष्येर्मुट् च इत्यनेन सूत्रेण सः औणादिकः ई इति प्रत्ययः तत्र भवति। अत्र सामान्येन यानि उदाहरणानि वयं द्रक्ष्यामः तेषु उदाहरणेषु अयम् ई ज्ञाः सकाशात् लप्स्यते, तद् उदाहरणेषु वयं द्रक्ष्यामः। अपि च तद् भिन्नः यः ई भवति, नाम ङी इति स्त्रीप्रत्ययभिन्नः यः ई भवति सः अत्र प्रकृते तस्यापि उदाहरणं सम्भवेत् इति तु वयं सर्वं सूत्रं पठित्वा एकवारं विचारयिष्यामः। भवतु। तर्हि स्वाङ्गात् यः ईकारः तदन्ता स्त्री, नाम प्रकृते पूर्वपदं स्त्रीलिङ्गे अपेक्षितम्, अपि च तस्य अन्ते ईकारः इति भवतु, अपि च सः ई इति कीदृशात् शब्दात् विहितः भवतु, यः शब्दः स्वाङ्गत्वं भजते, स्वाङ्गवाचकः यः शब्दः भवति। अस्माभिः स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति सूत्रं पठितम् आसीत्। स्त्रीप्रत्ययप्रकरणे भवन्तः स्मरेयुः इति अहं चिन्तयामि। तत्र स्वाङ्गलक्षणम् अस्माभिः पठितम् आसीत्। कथं पठितं तत्र? अद्रवं मूर्तिमत्स्वाङ्गं प्राणिस्थमविकारजम् अतत्स्थं तत्र दृष्टं च तेन चेत्तत्तथायुतम् इति। तच्च त्रिधा त्रिविधं स्वाङ्गं वयं तत्र पठितवन्तः। तत् स्वाङ्गत्वम् अपि बुद्धौ भवतां स्यात् इति चिन्तयामि। तस्य च तत्र उदाहरणानि यानि अस्माभिः दृष्टानि आसन्, अतिकेशी, चन्द्रमुखी इत्यादीनि यानि दृष्टानि, तानि अपि भवतां बुद्धौ स्युः इति चिन्तयामि। विकल्पेन तत्र ङीप् क्रियते, तेन विकल्पेन ङीष् क्रियते स्म। केन? स्वाङ्गाच्चोपसर्जनादसंयोगोपधात्। कः तस्य अर्थः? असंयोगोपधम् उपसर्जनं यत्स्वाङ्गम् तदन्तात् अदन्तात् प्रातिपदिकात् वा ङीष् इति। ङीष् प्रत्ययः तेन क्रियते। अतः तदेव स्वाङ्गम् अत्रापि अस्माभिः अवगन्तव्यम्। अद्रवं मूर्तिमत्स्वाङ्गम् भवतु। तर्हि स्वाङ्गस्पष्टता अस्माकं वर्तते। स्वाङ्गं किं भवति इति वयं जानीमः। अतः प्रकृते इदानीं प्रवर्तनीयम्। तर्हि तादृशस्वाङ्गवाचकात् विहितः यः ईकारः, स्वाङ्गात् यः ईकारः तदन्ता स्त्री, नाम तादृश ईकारान्त स्त्रीलिङ्गशब्दः यः वर्तते सः पुंवत्त्वं न प्राप्नोति, तस्य पुंवत्त्वं न भवति इत्यर्थः इति कथयति किल। उदाह्रियते किं? सुकेशी भार्यः इति। कथं विग्रहः क्रियते? सुकेशी आदौ साधनीयं खलु। सुशोभनाः केशाः यस्याः सा सुकेशी इति। यदा शोभनार्थे तत्र सु इति उपयुज्यते। सु इति शब्दः अथवा पूर्वपदं यद् भवति तद् शोभनार्थे उपयुज्यते। शोभनाः केशाः यस्याः सा सुकेशी। शोभनार्थे सु इति उपयुक्तं चेत् शोभनाः केशाः यस्याः इति बहुव्रीहि आदौ भवति। बहुव्रीहौ तदेव समासः प्रातिपदिकसंज्ञा सुब्लुक् सुकेश इति आयाति। सुकेश इति तत्र केश इत्यस्य स्वाङ्गत्वं वर्तते इति कृत्वा कथयति अग्रे स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इत्यनेन सूत्रेण ङीष् इति भवति। अतः सुकेश इ भत्वात् शकारोत्तरवर्ती यः अकारः अस्ति तस्य लोपः भवति। सुकेश इ सुकेशी इति सिद्ध्यति।
तत्र कथयति स्त्रियाः पुंवद्भाषितपुंसकादनो इति प्राप्तस्य निषेधः। तर्हि सुकेशी भार्या यस्य सः इत्यत्र तदेव स्त्रियाः पुंवद् इत्यनेन पुंवत्वं प्राप्तं, यतः तस्य कृते यद्यदपेक्षितं तत्तत् सर्वं प्रकृते वर्तते। सुकेशशब्दस्य भाषितपुंस्कत्वमपि वर्तते, सुकेशी इति शब्दस्य भाषितपुंस्कत्वात् तस्य तदेव पुंवत्वं प्राप्तम् एतेन निषिध्यते। अपि च सुकेशशब्दात् अत्र ई इत्यपि विहितः। सः ई कथम् आगतः? स्वाङ्गाचोपसर्जनादसंयोगपदात् इत्यनेन विहितः यः ङीष्, तस्मात् सः ई इति लब्धः वर्तते। अतः प्रकृते तत्र सुकेशी इति आयाति। अतः तस्य पुंवद्भावस्य निषेधः एतेन भवति। अतः सुकेशी भार्यः इत्येव प्रयोक्तुं शक्नुमः, सुकेशभार्यः इति नोपयुज्यते इत्यर्थः। अग्रे कथयति, प्रत्युदाहरणं वदति मूले स्वाङ्गात् किं पटुभार्यः इति। अत्र पट्वी भार्या यस्य सः पटुभार्यः इति भवति। तर्हि अत्र पटु इति शब्दः यः वर्तते सः स्वाङ्गवाचकः नास्ति। अद्रवं मूर्तिमत् स्वाङ्गं प्राणिस्थमविकारजम् अतत्स्थं तत्र दृष्टं च तेन चेत् तत्तथा युतम् इति सूत्रे यत् स्वाङ्गलक्षणं त्रिधा प्रपञ्चितं तत् स्वाङ्गलक्षणानुसारं पटु इत्यस्य स्वाङ्गत्वं न गम्यते। पटु इति शब्दस्तु गुणवाचकः वर्तते। अतः प्रकृते पुंवद्भावः भवत्येव। पुंवद्भावे सति तत्र पट्वी इत्यत्र तत्र ङीषः निवृत्तिः भवति, पटु इत्येव लभ्यते, पटुभार्यः इति रूपं सिद्ध्यति। अतः पटुभार्यः पट्वी भार्या यस्य सः इत्यस्मिन् प्रयोगे तत्र पट्वी इत्यत्र पश्यन्तु ईकारः अन्ते अस्ति, परन्तु स्वाङ्गत्वं पटुशब्दस्य नास्ति। अतः यदि सूत्रे स्वाङ्गात् इति नोच्येत, ईतः एतावदेव यदि सूत्रं क्रियेत, तर्हि स्वाङ्गभिन्नस्य शब्दस्य पट्वी इत्यस्यापि पुंवत्वं स्यात्। तथा चेत् पट्वी भार्यः इति अनिष्टप्रयोगः स्यात्। सः अनिष्टः प्रयोगः यथा न लभ्येत तदर्थं तत्र स्वाङ्गात् इत्युच्यते। पट्वी शब्दस्तु स्वाङ्गवाचकः नास्ति इति कृत्वा तत्र पुंवद्भावः भवत्येव। अतः पटुभार्यः इति सिद्ध्यति इत्यर्थः। एवं खलु? तदे व्याख्यायामपि इदमेव उक्तं खलु, पट्वी भार्या यस्येति विग्रहः पटुत्वस्य अस्वाङ्गत्वान्न पुंवत्वनिषेधः, किन्तु पुंवत्वे वोतो गुणवचनातिरि ङीषो निवृत्तिरिति भावः। वोतो गुणवाचकः सः शब्दः, वोतो गुणवचनात् यः ङीषु विहितः भवति तस्य निवृत्तिः जायते इत्यर्थः। अतः सूत्रे तत्र स्वाङ्गात् इति पदस्य अपेक्षा वर्तते इत्यर्थः। एवं खलु? अग्रे वर्तते उदाहरणं, प्रत्युदाहरणं। किं पृच्छति? ईतः किम् अकेशभार्यः इति कथयति। अकेशभार्यः इत्यत्र यत् पूर्वपदं भवति तद् ईकारान्तं न भवति, आकारान्तः भवति। सः कथं पश्यन्तु, कथं सिद्ध्यति चेत् कथयति अग्रे। अविद्यमानाः केशाः यस्याः सा अकेशा इति खलु? तत्रुच्यते नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति अस्माभिः अस्मिन्नेव प्रकरणे बहुव्रीहि प्रकरणे एव तद्वार्तिकं पठितं वर्तते। अतः इत्यनेन तत्र बहुव्रीहिः भवति। अपि च तेनैव वार्तिकेन विद्यमानशब्दस्य लोपोऽपि भवति। अविद्यमानः पुत्रः यस्य सः अपुत्रः इति रूपं यथा अस्माभिः साधितं तद्वदेव प्रकृतेऽपि इदं रूपं सिद्ध्यति। एवं खलु? अतः विद्यमानशब्दस्य लोपः भवति। किमायाति? अविद्यमानाः केशाः यस्याः सा
इति बहुव्रीहि क्रियते तर्हि अकेश इति शब्दः लभ्यते। तदेव सुब्लुक् प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं विधाय तत्र अकेश इति लभ्यते। तदा अकेश इत्यवस्थायां कथयति अग्रे प्रकृते स्वाङ्गत्वेऽपि न ङीष्। केशाः स्वाङ्गत्वं भजन्ते अतः तथापि अत्र ङीष् न भवति। कुतः? तत्र स्मरन्ति भवन्तः अस्माभिः स्त्रीप्रत्ययप्रकरणे अन्यः एकः निषेधोऽपि पठितः आसीत्। कः सः? सहनयविद्यमानपूर्वाच्च इति। सहनयविद्यमानपूर्वात् स्वाङ्गात् ङीष् न भवति इति तेन उक्तं। तत्र स्त्रीप्रत्ययप्रकरणे एव अस्माभिः इदं पठितम् आसीत्। अतः कः तस्य अर्थः? तदेव सहनयविद्यमानपूर्वात् स्वाङ्गवाचकात् ङीष् न भवति इति तस्य अर्थः अस्माभिः पठितः। अतः ङीष् न भवति इति कृत्वा प्रकृते टाबेव भवति। तदेव कथयति अग्रे अतष्टाबेव अकेशा इति टाबन्तः प्रयोगः सिद्ध्यति। ईकारान्तः प्रयोगः नाम ङी प्रत्ययान्तः तु अयं शब्दः न भवति। अतः विग्रहः कथं क्रियते? अकेशा भार्या यस्येति विग्रहः इति। तर्हि कथयति अग्रे स्वाङ्गत्वेऽपि ईकाराभावात् नपुंवत्व निषेधः। ईकाराभावात् न पुंवत्व निषेधः अपितु पुंवत्वं भवत्येव। तत्र पुस्तके ईकाराभावान्न इति व्याख्यायाम् एतदनन्तरं तत्र स्पेस् किञ्चित् स्थापनीयं। किञ्चित् यतः तत् स्पेस् नास्ति इति कृत्वा किञ्चित् ईकाराभावान्न इति एकं पदं पुंवत्वनिषेधः इति अग्रे गत्वा अपरं पदं। यद्यपि ईकाराभावात् इति एकं पदं भवति तदनन्तरं न इति एकं पदं भवति, परन्तु तयोः तु सन्धिः कृतः, परन्तु न अपि च पुंवत्वनिषेधः अनयोः मध्ये सन्धिः नास्ति। अतः तत्र मध्ये किञ्चित् स्थलम् अपेक्षितं, डिस्टेन्स् स्पेस् अपेक्षितम् इत्यर्थः। अतः स्वाङ्गत्वेऽपि ईकाराभावात् पुंवत्वनिषेधः न भवति। अतः एव अग्रे कथय किं कथय किन्तु पुंवत्वे टापो निवृत्तिरिति भावः। पुंवत्वे सति टाप् निवर्तते अकेशभार्यः इति रूपं निर्मीयते। भार्या इत्यस्य तु ह्रस्वः अस्माभिः ज्ञायते एव। स्वाङ्गाचोपसर्जना किं तद् गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वविधानं क्रियते इत्यर्थः। अतएव तत्र सूत्रे ईतः इत्युच्यते। यदि ईतः इति नोच्येत तर्हि सूत्रं कियत् स्यात्? स्वाङ्गात् च इत्येतावदेव सूत्रं स्यात्। तथा चेत् सः स्वाङ्गवाचकात् परः ईकारः भवतु, नाम स्वाङ्गवाचकात् ईकारः विहितः वा भवतु, नाम ङी विहितः भवतु अथवा टाप् विहितः भवतु, सर्वत्रापि तत्र पुंवद्भावस्य निषेधः प्रसूयेत। तथा चेत् अकेशाभार्यः इति अनिष्टः प्रयोगः लभ्येत, परन्तु प्रयोगः अपेक्षितः अस्ति अकेशभार्यः इत्येव। अतः प्रकृते अकेशभार्यः इत्यत्र तत्र पुंवत्वस्य निषेधः स्वाङ्गाचेतः इति न प्रवर्तेत इति तदर्थमेव तत्र ईत इति ग्रहणं कृतं वर्तते इत्यर्थः। एवं खलु? अत्र सूत्रे वार्तिकं किञ्चन पठ्यते। वार्तिकम् एवं भवति, किम्? अमानिनीति वक्तव्यम् इति। अमानिनि तत्र सप्तमी विभक्तेः एकवचनं भवति। इति अव्ययपदं भवति। वक्तव्यम् इति तत्र प्रथमा विभक्तेः एकवचनं भवति। किं कथयति? अस्य व्याख्यां कथं करोति व्याख्याता? स्वाङ्गाच्चेति यो यन्निषेधः वर्तते, कथयति स्वाङ्गाच्चेति निषेधः मानिन् शब्दे परतः। मानिनि इति सप्तमी अस्ति खलु, तत्र अमानिनि इति सप्तमी अस्ति खलु, अतः तस्मिन् इति निर्दिष्टे इति परिभाषा उपतिष्ठते। मानिन् शब्दे परतः न भवति इति वक्तव्यम् इत्यर्थः इति। तर्हि किमुदाहरणम्? तत्र सुकेशमानिनी इति वर्तते। सुकेशिं मन्यते इत्यर्थे, आत्मानं सुकेशिं मन्यते इत्यर्थे वा अथवा तदेव
कस्मिन् उदाहरणे सुकेशमानिनि स्त्रीलिङ्गे उदाहृतं सत्यं सत्यं तर्हि अन्यां सुकेशीं मन्यते इत्यपि भवितुमर्हति आत्मानं सुकेशीं मन्यते इत्यपि भवितुमर्हति परन्तु अत्र तादृशं विशेषम् अनुक्त्वैव व्याख्यात्रा किम् उच्यमानं वर्तते सुकेशीं मन्यते इति विग्रहे सति सुकेशीम् इति उपपदत्वात् मन् धातोः णिनि प्रत्ययः केन मनश्च इत्यनेन तर्हि किं लभ्यते का स्थितिः आयाति सुकेशी मन् णिनि उपधः वृद्धिः णिनि इत्यस्य किम् अवशिष्यते इन् उपधः वृद्धिः केन एतेन एव खलु अस्माकम् अत उपधायाः का स्थितिः जाता सुकेशीमान् इन् सुकेशीमानिन् उपपदमतिङ् इत्यनेन उपपदसमासः भवति ततः सुब्लुकु सुपः लुक् भवति किं लभ्यते सुकेशीमानिन् इति नान्तलक्षणङीश्च भवति सुकेशीमानिन् इ सुकेशीमानिनि सुकेशीमानिनि इत्यवस्थायां सुप्रत्ययः हल्ङ्यादिना तस्य लोपः एवं खलु तर्हि प्रकृते पुंवत्वं भवति पुंवत्वे ङीषो निवृत्तिरिति भावः केन पुंवत्वं भवति मानिन् प्रत्यये परतः क्यङ्मानिनोश्च इति सूत्रं पठितं खलु अस्माभिः एतयोः परतः पुंवत् तेन पुंवद्विधानं भवति पुंवत्वे सति तत्र प्रयोगः भवति सुकेशमानिनी इति एव यदि इदं वार्तिकं नोच्येत तर्हि वार्तिका भावे तु तत्र सुकेशी इति ईकारान्तत्वात् स्वाङ्गत्वाच्च स्वाङ्गाच्चेतः इत्यनेन पुंवत्वस्य निषेधः स्यात् यदि सुकेशीमानिनी इति अनिष्टः प्रयोगः स्यात् परन्तु प्रयोगस्तु तत्र अपेक्षितः सुकेशमानिनी इत्येव अतः अमानिनी इति वक्तव्यम् इति वार्तिककारेण अयं नियमः इदं वचनम् अत्र आरब्धं वर्तते इत्यर्थः एवं खलु अतः एतावान् विशेषः वर्तते स्वाङ्गाच्चेतः इति सूत्रगतः भवतु इदानीं वयम् अग्रे पठिष्यामः अग्रिमं निषेधं पठिष्यामः अग्रिमः निषेधः भवति निषेधविधायकं सूत्रम् इत्थं भवति किम् जातेश्च इति जातेः षष्ठीविभक्तेः एकवचनं भवति च इति अव्ययपदं भवति नकोपधायाः इत्यतः न इति अनुवर्तते स्त्रियाः पुंसकादनु इति अनुवर्तते उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव कथयति ईत् इति अस्वरितत्वान्नानुवर्तते नाम गतसूत्रमेव वर्तते खलु किं स्वाङ्गाच्चेतः तथा ईतः इति पदं नानुवर्तते कुतः तस्य अस्वरितत्वात् तेषामेव अनुवर्तनं भवति अथवा तैरेव अधिकारादिकं ज्ञाप्यते ये स्वरितचिह्नः युक्ताः भवन्ति इति तत्र स्वरितेनाधिकारः इत्यपि वचनं भवति तेन अधिकाराः अपि ज्ञाप्यन्ते परन्तु स्वरितत्वात् अनुवृत्तयः अपि तत्र ज्ञाप्यन्ते तर्हि तत्र स्वाङ्गाच्चेतः इत्यत्र अस्वरितत्वं वर्तते तस्य ईतः इति पदस्य इति कृत्वा तस्य प्रकृते अनुवृत्तिः न भवति इत्यर्थः भवतु तस्य अनुवृत्तिः न भवति सत्यम् अस्तु न भवति सम्यक् तर्हि अग्रे किम् इति अभिप्रेत्याः किमाह जातेः परः यः स्त्रीप्रत्ययः इति सूत्रार्थः द्रष्टव्यः इत्यर्थः किमुक्तं जातेः परः यः स्त्रीप्रत्ययः तदन्तन्न पुंवत् इति नाम जातिवाचकात् शब्दात् परः यः स्त्रीप्रत्ययः भवति तत्प्रत्ययान्तः शब्दः पुंलिङ्गत्वं न भजते इति अस्य अर्थः वर्तते
इदानीम् अत्रापि अहम् इदं स्मारयितुमिच्छामि। स्त्रीप्रत्ययप्रकरणे अस्माभिः जातिलक्षणं विस्तरेण पठितम् आसीत्। यथा त्रिधा स्वाङ्गत्वं पठितं तद्वदेव त्रिधा जातिलक्षणमपि भाष्योक्तं, तत्र सूक्ष्मतया विचारितं, सर्वाणि उदाहरणानि च तत्र अस्माभिः दृष्टानि आसन्। अतः तत् इदानीं किञ्चित् स्मर्तव्यं। तच्च अस्माभिः जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रपठनवेलायाम् अपि स्मृतमासीत्। अतः तद् इदानीं बुद्धौ संस्थाप्य अग्रे पठनीयम्। कथमासीत् जातिलक्षणम्? तत्र उक्तम् आकृतिग्रहणा जातिः लिङ्गानाञ्च न सर्वभाक् सकृदाख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह। अतः तत्र इदं त्रिविधं जातिलक्षणं बुद्धौ स्थापयन्तु, तत्रत्यानि उदाहरणानि अपि बुद्धौ स्थापयन्तु। तदनुगुणम् इदानीम् अत्र अस्माभिः चर्चा करिष्यते। उदाहरणं वर्तते किम्? शूद्रा भार्यः इति। कथं विग्रहः? शूद्रा भार्या यस्य सः शूद्रा भार्यः। तर्हि भोः तत्र शूद्रा इति जातित्वं तत्र कथम् इति चेत् जातित्वम् अस्ति यदि तर्हि तत्र एतद् जातेरस्त्रीविषयादयोपधात् इत्यनेन सूत्रेण ङीष् कुतो न इति चेत् सापि व्यवस्था अस्माभिः विस्तरेण स्त्रीप्रत्यये प्रकरणे पठिता। नाम अत्र ङीष् न भवति शूद्रशब्दात् जात्याख्यायां, नाम जातौ जातिविवक्षायां तत्र ङीष् न भवति, अपि तु टाब् एव भवति। तत्र वार्तिकं किञ्चन पठितम् आसीत् अस्माभिः। अजाद्यतष्टाप् इत्यत्रैव किं तत् स्मारयति, व्याख्याता स्मारयन् अस्ति किम्? शूद्रा च महत्पूर्वा इति जातिलक्षणङीषोपवादष्टापू इति। शूद्रा च महत्पूर्वा जातिः इति जातिलक्षणः ङीष् प्राप्यते, परन्तु एतेन वार्तिकेन तस्य निषेधः क्रियते। शूद्रा अमहत्पूर्वः शूद्रशब्दः यः वर्तते, नाम स्वतन्त्रः केवलशूद्रशब्दः एव वर्तते, तस्मात् जातित्वविवक्षायां ङीष् न भवति, जातिलक्षणः ङीष् न भवति, अपि तु टाबेव भवति इति तस्य वार्तिकस्य अर्थः विस्तरेण अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितः अथवा पठ्यते। तर्हि प्रकृते शूद्रा इत्येव भवति, शूद्री इति न भवति, एवं खलु? तर्हि तत्र उच्यते। तर्हि प्रकृते शूद्रा इति शब्दः जातिवाचकः अस्ति एव। अतः शूद्रा भार्या यस्य सः इति विग्रहे तत्र शूद्रा इत्यस्य पुंवत्वं प्राप्तं केन? स्त्रियाः पुंवद्भाषितपुंसकादनुंस्ता समानाधिकरणे स्त्रियामपूरणी प्रियादिषु इत्यनेन पुंवद्भावः प्राप्तः, परन्तु कथयति पुंवत्वनिषेधात्, नाम पुंवत्वनिषेधः कृतः खलु केन? जातेश्च इत्यनेन पुंवत्वनिषेधात् टापो निवृत्तिः। टाप् न भवति इत्यर्थः, सः निवर्तते, सः टापः क्षन्तव्यः, पुंवत्वनिषेधः न टापो निवृत्ति। सत्यं टापः निवृत्तिः न भवति। कुतः? यदा पुंवद्भावस्य निषेधः एव न प्रवृत्तः तर्हि स्त्रीलिङ्गं तथैव तिष्ठति। स्त्रीलिङ्गं यदि तथैव तिष्ठति तर्हि स्त्रीलिङ्गं निमित्तीकृत्य आगतः प्रत्ययोऽपि तथैव तिष्ठति। अतः तत्र शूद्रा भार्यः इत्येव उच्यते, न तु शूद्रभार्यः इत्युच्यते इत्यर्थः, जातेश्च इति निषेधबलात् इति एकम् उदाहरणम्। अपरम् उदाहरणम् किम्? ब्राह्मणी भार्यः इति। कथं विग्रहः? ब्राह्मणी भार्या यस्य सः ब्राह्मणी भार्यः इति। तत्र वृषली इत्यादि पठितमासीत्। यथा अस्माभिः जातेरस्त्रीविषयादयोपदः तद्वत् ब्राह्मणी इत्यपि सिद्ध्यति, जाति शब्दः वर्तते इति कृत्वा तत्र कथयति पुंवत्वनिषेधः नशारङ्गरवादिज्ञीनः निवृत्तिः इति। ब्राह्मणी भार्या इत्यत्रापि पुंवत्वस्य प्राप्तिः केन?
तदेव भाषितपुंसकात् इत्यनेन, परन्तु तस्य निषेधः भवति केन, जातेश्च इत्यनेन। अतः ब्राह्मणशब्दात् स्त्रीत्वविवक्षायां शारङ्गरवाद्ययोगीन् इत्यनेन यः गीन् प्रत्ययः प्रकृतिविहितः वर्तते ब्राह्मणी इत्यत्र, तस्य निवृत्तिः न भवति, नाम सः तथैव तिष्ठति। अतः ब्राह्मणी भार्या यस्य सः ब्राह्मणी भार्यः इत्येव भवति। तत्र गोस्त्रीयोरुपसर्जनस्य इत्यनेन भार्या इत्यत्र विद्यमानस्य आ इत्यस्य ह्रस्वः भवति, ब्राह्मणी भार्यः इत्येव प्रयोगः भवति इत्यर्थः। एवं खलु। इदानीम् अग्रे कश्चन विचारः अत्र प्रस्तूयते। भवन्तः स्मरेयुः अस्माभिः ठक्छसोश्च इत्यत्र कश्चन विचारः विहितः आसीत्। ठक्छसोश्च इत्यत्र वा अथवा न ततः अपि पूर्वं भस्याढे तद्धिते, ढभिन्ने तद्धिते परतः भसौन्यकस्य पुंवत्वं भवति, एवं खलु। तद् वार्तिकं भवन्तः स्मरेयुः। तत्र उदाहरणमपि एकम् अस्माभिः तस्य उदाहरणं पठितमासीत्। हस्तिनीनां समूहः हास्तिकम्। तत् सम्यक्तया स्मरन्तु, तत्र बुद्धिं कुर्वन्तु। यतः अग्रिमः विचारः अधुना यः प्रकृतिग्रन्थकारेण क्रियते, तस्य विचारस्य तेन वार्तिकेन अपि च तस्य वार्तिकस्य उदाहृतेन उदाहरणेन वर्तते। हस्तिनीनां समूहः हास्तिकम् इति। तर्हि हस्तिनी इति शब्दात् तत्र तस्य समूहः इत्यस्मिन् अर्थे ठक् इति प्रत्ययः खलु क्रियते स्म। अचित्तहस्तिधेनोष्ठक् इति, स च ठक् ढभिन्नः। ढभिन्नः इति कृत्वा तस्य इकादेशः हस्तिनी इत्यस्य भत्वं लभ्यते स्म। भत्वा तत्र पुंवत्वं भवति स्म। हस्तिन् इति लभ्यते स्म। अतः हस्तिन् इत्यवस्थायां तत्र हस्तिन इक आदिवृद्धिः हास्तिन इक, ततः टेर्लोपः भवति स्म नस्तद्धिते इत्यनेन हास्त् इक हास्तिक सु अम्पूर्वरूपं हास्तिकम् इति रूपम् अस्माभिः साधितम् आसीत् इति स्मरेयुः भवन्तः। तत्र कथयति इदानीं ठक्छसोश्च इति वार्तिकमपि बुद्धौ संस्थाप्य प्रकृतजातेश्च इति यः निषेधः पठितः तमपि निषेधं बुद्धौ संस्थाप्य अग्रिमः विचारः श्रोतव्यः। किं कथयति पश्यन्तु। ननु व्याख्याता अवतरणिकां बध्नन् कथयति। ननु हस्तिनीनां समूहः हास्तिकम् इत्यत्र अचित्तहस्तिधेनोष्ठक् इति ठकी हस्तिनी शब्दस्य भस्याढे इति कथं पुंवत्वं, नाम तेन पुंवत्वं न स्यात् खलु। कुतः पुंवत्वे कः क्लेशः इति चेत् अग्रे कथयति। जातेश्च इति निषेधात्। जातेश्च इति निषेधः प्रवर्तते खलु। कुतः? यतः हस्तिनी इत्यस्य तत्र जातित्वं वर्तते। अतः जातेश्च इत्यस्य निषेधात् कथं पुंवत्वं कथं हास्तिकम् इति रूपं तर्हि साधितं पूर्वं ठक्छसोश्च भस्याढे तद्धिते इत्यत्र इति शङ्कायां जातायां कथयति। इत्यतः आह किमाह मूले सौत्रस्य एव अयं निषेधः। किमुक्तं? सौत्रस्यैव अयं निषेधः। नाम अयं निषेधः सौत्रस्य एव वर्तते। कोऽर्थः? नाम सूत्रविहितस्य इत्यर्थः इति। नाम सूत्रेण विहितस्य पुंवद्भावस्य एव अयं निषेधः वर्तते। कः? जातेश्च। केनचन वार्तिकेन विहितः यः पुंवद्भावः तस्य निषेधः जातेश्च इत्यनेन न क्रियते। तदेव कथयति अग्रे। भस्याढे इति तु वार्तिकमिति भावः। नाम भस्याढे इत्यनेन प्राप्यमाणः यः पुंवद्भावः सः तु वार्तिकद्वारा विहितः पुंवद्भावः वर्तते। अतः प्रकृते जातेश्च इत्यनेन तस्यैव पुंवद्भावस्य निषेधः क्रियते यः सूत्रेण विहितः वर्तते। तर्हि तत्र जिज्ञासा जायते, एतादृशः अर्थः कुतः स्वीक्रियते भवता? सूत्रे किमस्ति वा? सूत्रे तु जातेश्च इत्येतावदेव उक्तम्।
अतः एतादृशः अर्थः कुतः भवता स्वीक्रियते इति चेत् एतादृशशङ्कायां तत्र अग्रे कथयति। किं कथयति? एतच्च नकोपधायाः इति सूत्रे भाष्ये स्पष्टम् इति। नकोपधायाः इति सूत्रे भाष्ये इदम् उक्तं वर्तते। अयं विचारः तत्र स्पष्टीकृतः वर्तते। अतः ऋषिणा भगवता पतञ्जलिना तत्र अयं सिद्धान्तः तदेव शब्दानाम् अन्वाख्यानं कुर्वता शब्दमर्यादान् दृष्ट्वा एव तत्र उक्तः वर्तते। अतः सः ऋषिप्रामाण्यात् अस्माभिः अयं सिद्धान्तः स्वीक्रियते। एतं सिद्धान्तं स्वीकृत्य अस्माभिः हास्तिकमित्यादिषु तत्र पुंवद्भावस्य निषेधः जातेश्च इत्यनेन न क्रियते। अतएव मूले उक्तवान् किम्? तेन हस्तिनीनां समूहः हास्तिकम् इत्यत्र भस्याढे इति तु भवत्येव। नाम भस्याढे इति तु तत्र नाम पुंवद्भावः भवत्येव इति, अन्यथा हास्तिकमिति प्रयोगः एव न स्यात्। तेन केन? सौत्रस्यैव अयं निषेधः इति सिद्धान्तस्य अंगीकारेण इत्यर्थः। एवं खलु? तर्हि एतावान् विशेषः एतत् सूत्रगतः भवति। इदञ्च सूत्रम् अहं चिन्तयामि अत्र अस्माभिः पुंवद्भावनिषेधस्य अन्तिमं सूत्रं पठितम्। अष्टाध्याय्यामपि एकवारं दृष्टिं कुर्मः। पश्यन्तु, पुंवद्भावप्रकरणं तत्र इतः आरब्धम्। स्त्रियाः पुंवद्भाषितपुंसकादनु समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु 33 सूत्रम् षष्ठाध्यायस्य तृतीयपादस्य। ततः तसिलादिष्वा कृत्वशुचः इति त्यङ्मानिनोश्च इति एतद् सूत्रद्वयम् इतोपि अस्माभिः पुंवद्भावविधायकं पठितम्। पुंवद्भावविधायकं सूत्रत्रयमेव पठितम्। तसिलादिष्वा कृत्वशुचः इत्यत्र तु अन्यानि वार्तिकानि तसिलादिष्वा कृत्वशुचः इति सूत्रस्य प्रपञ्चभूतानि एव आसन्, परिगणनपरकाणि एव आसन्। पुंवद्भावस्तु तसिलादिष्वा कृत्वशुचः इत्यनेन एव वार्तिकानां सहकारेण इत्यर्थः। ततः निषेधः आरब्धः। निषेधे प्रथमं सूत्रं नकोपधायाः, ततः संज्ञापूरण्योश्च, ततः वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे, ततः स्वाङ्गाच्चेतः, ततः जातेश्च इति पञ्चसूत्राणि पुंवद्भावनिषेधविधायकानि अस्माभिः पठितानि। ततः परम् इतोपि एकं पुंवद्भावविधायकं सूत्रं वर्तते। किं? पुंवत्कर्मधारय जातीयदेशीयेषु अष्टाध्यायीक्रमे। तत्तु सूत्रम् अस्माभिः तत्र तत्पुरुषप्रकरणे सविस्तरं पठितम्। अधुना वयं पुंवद्भावप्रकरणस्य विधानस्य अपि च निषेधस्य पठनानन्तरं पुनः बहुव्रीहिसमासविधाने प्रविशन्तः स्मः। पश्यन्तु, अनेकमन्यपदार्थे इति सूत्रस्य प्रपञ्चं कियत् दीर्घं तर्हि तत्र कियत्यः अन्याः अपि व्यवस्थाः सम्बद्धाः सन्ति। इतोपि न समाप्ताः ताः व्यवस्थाः। अनेकमन्यपदार्थे इत्यनेन सम्बद्धाः व्यवस्थाः इतोपि अग्रे सन्ति। परन्तु सद्यः वयम् इदानीम् अन्यत् बहुव्रीहिसमासविधायकं विशिष्टं सूत्रं पठितुं गच्छन्तः स्मः। तस्य सूत्रस्य आरम्भः इदानीं करिष्यते। अतः पुनः अस्माभिः इदानीं षष्ठाध्याये स्थितात् पुंवतविधानात् द्वितीयाध्यायं प्रति गम्यमानं वर्तते। तत्र बहुव्रीहिप्रकरणस्य अस्माभिः बहुव्रीहिसमासविधायकस्य सूत्रद्वयं पठितं। तत्रापि वस्तुतः एकं सूत्रं तु अधिकारपरकमेव, शेषो बहुव्रीहिः। अपि च बहुव्रीहिसमासविधायकं सूत्रम् अन्यत् पठितम् अनेकमन्यपदार्थे इति एतत् सूत्रद्वयमेव एतावता अस्माभिः पठितं वर्तते। अतः तत्र उच्यते, किमुच्यते इति चेत् अग्रिमं सूत्रं कथं वर्तते। सूत्रपाठम् एकवारं करोमि।
संख्यया व्ययासन्नादूराधिकसंख्या संख्येये इति भवति सूत्रम्। साक्षात् अनेकमन्यपदार्थे इति सूत्रात् अग्रिमं सूत्रम् इदं भवति। तत्रोच्यते पदच्छेदः आदौ। कथं पदच्छेदः? कति पदानि सूत्रे सन्ति इति चेत् सूत्रे 3 पदानि सन्ति। कानि तानि इति चेत् तत्र संख्यया इति एकं पदं भवति, अपरं पदं भवति, द्वितीयं पदं भवति अव्ययासन्नादूराधिकसंख्याः इति। तृतीयं पदं भवति संख्येये इति। अत्र अस्माभिः पदच्छेदोऽपि द्रष्टव्यः, विग्रहः द्रष्टव्यः। पदच्छेदः दृष्टः, समस्तपदे विग्रहः द्रष्टव्यः। समस्तपदम् अत्र एकमेव वर्तते, तच्च द्वितीयम् अव्ययासन्नादूराधिकसंख्याः इत्येव प्रथमा विभक्तेः बहुवचनान्तं भवति। प्रथमं पदं किं? संख्यया। तत्र का विभक्तिः? तत्र तु तृतीया विभक्तेः एकवचनं भवति। संख्या इति शब्दस्य तृतीया विभक्तेः एकवचने लतया इतिवत् संख्यया इति प्रयोगः भवति। द्वितीयं पदं तु प्रथमा विभक्तेः बहुवचनान्तं वर्तते। तृतीयं पदं संख्येये इति यद् पदं वर्तते तत्तु सप्तमी विभक्तेः एकवचने अस्ति। एवं खलु? अतः द्वितीयस्य पदस्य पदच्छेदं पश्यामः। किमुच्यते? अव्ययञ्च आसन्नश्च अदूरश्च अधिकश्च संख्या च अव्ययासन्नादूराधिकसंख्याः इति इत्यत्र इतरेतरयोगद्वन्द्वसमासः वर्तते। अचिरेणैव इतरेतरयोगद्वन्द्वः कः, समाहारद्वन्द्वः कः, तत्र अन्वाच्यत्वं किं, समुच्चयत्वं किं, तत्सर्वं द्वन्द्वसमासप्रकरणे वयं बहुव्रीहिसमासानन्तरं पठिष्यामः। भवतु सामान्यः परिचयः तु अस्माकम् अस्ति एव, यतः तत्र प्रसङ्गानुरोधेन इतरेतरलक्षणम्, इतरेतरयोगद्वन्द्वलक्षणं, समाहारद्वन्द्वलक्षणम् अस्माभिः असकृदुक्तं वर्तते। भवतु। अनुवर्तनं केषां पदानां भवति तद्द्रष्टव्यं। प्रकृते शेषो बहुव्रीहिः इत्यस्मात् बहुव्रीहिः इत्यनुवर्तते। महाविभाषाधिकारे स्मः वयं, तदपि न विस्मर्तव्यं। विभाषापरिबहिरञ्च वः पञ्च, विभाषा ततः अपरिबहिरञ्च वः पञ्चम्या इति सः विभाषाधिकारोऽपि न विस्मर्तव्यः। नाम पक्षे वाक्यमपि भवति। नित्यसमासास्तु यत्र यत्र भवन्ति तत्र तत्र अस्माभिः दृष्टाः एव प्रतिपादितं चापि। अस्तु। प्राक्कडारात् समासः इत्यतः समासः इत्यनुवर्तते। भवतु। अधुना व्याख्याता किं कथयन्नस्ति तत् पश्यामः। कथयति शेषग्रहणम् अनेकमन्यपदार्थे इति च निवृत्ते। नाम शेषग्रहणम् इति अपि च अनेकमन्यपदार्थे इति च सूत्रम् एतद्द्वयमपि इदानीं निवृत्तिं प्राप्नोत्। एतत् सूत्रं प्रति तयोः अनुवर्तनं न भवति। कुतः? यतः एषः बहुव्रीहेः प्रकारः किञ्चित् भिन्नः वर्तते। अत्र अन्यपदार्थत्वं भवति इति न भवति। अपि च शेषग्रहणेन पूर्वं यद्यद् किमपि अस्माभिः बहु किमपि ज्ञापितम् आसीत्, ज्ञातम् आसीत्, नाम तदेव तत्र बहुविधः सूत्रार्थाः तत्र अस्माभिः दृष्टाः, बहवः सिद्धान्ताः तत्र अस्माभिः लक्षिताः आसन्। ते सर्वेपि सिद्धान्ताः प्रकृते तत्र न सम्बध्यन्ते, अनेकमन्यपदार्थे इत्यत्रैव सम्बध्यन्ते इत्यर्थः। भवतु। अग्रे कथयति बहुव्रीहिः इत्यनुवर्तते। सः विचारः अस्माभिः कृतः एव। सुप्सुपा इति च अनुवर्तते, सुप्सुपा इत्यपि अनुवर्तते। गतसूत्रे तु सुप्सुपा इत्यस्य अनुवर्तनं न स्वीकृतमासीत्। तत्र कुतः? तदेव युक्त्या तत्र अस्माभिः अपेक्षितः सूत्रार्थः कृतः आसीत्। अस्तु। अग्रे कथयति
संख्येये इत्येतत् संख्यया इत्यत्र अन्वेति। एवं खलु? नाम संख्येये विद्यते या संख्या तत्र अन्वयः वर्तते तस्याः, तस्य पदस्य, कस्य संख्येये इत्यत्र। नाम संख्येये विद्यमाना या संख्या तया संख्यया अव्ययादयः समस्यन्ते इत्यर्थः। नाम अत्र पूर्वपदत्वेन तिष्ठन्ति अव्ययादयः। अव्ययासन्नादूराधिकसंख्याः एते पूर्वपदत्वेन तिष्ठन्ति। अपि च उत्तरपदत्वेन प्रकृते तादृशी संख्या तिष्ठति या संख्या संख्येये भवति, अर्थात संख्येयार्थे भवति। संख्येये इति या तत्र सप्तमी श्रूयते सा सप्तमी निमित्त सप्तमी नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा तत्र नोपतिष्ठते। नाम सा संख्या नाम काचित् संख्या संख्येये भवतु, संख्येयार्थे भवतु। संख्या अर्थद्वये उपयुज्यन्ते लोके। संख्यार्थे संख्याः उपयुज्यन्ते, अपि च संख्येयार्थे संख्याः उपयुज्यन्ते। संख्येयत्वं किं संख्यात्वं किं नाम एतद्धर्मद्वयं यद् वर्तते संख्यायाः तस्य अचिरेण एव अस्माभिः विस्तरेण प्रकृते स्पष्टीकरणं करिष्यते। एकैकोऽपि विषयः ध्यानेन श्रोतव्यः, नूनमेव तत्र स्पष्टीकरणं भविष्यति। भवतु। एवं तर्हि किं कथयति चेत् अग्रे कथयति नाम एतां पङ्क्तिम् उक्त्वा कां पङ्क्तिं संख्येये इति एतत् पदं संख्यया इत्यत्र अन्वेति। नाम तस्य सम्बन्धः संख्यया वर्तते इत्यर्थः। संख्यया इति तृतीयान्तं यद् वर्तते तत्र संख्येये इत्यस्य सम्बन्धः वर्तते। अग्रे कथयति संख्यया परिच्छेद्यं संख्येयं भवति। एवं खलु? अत्रैव स्पष्टीकर्तव्यः विषयः। अत्रैव अहं यद्यपि वक्ष्यति, अग्रे अयम् अपि वक्ष्यति, परन्तु सारल्येन अत्रैव वदन्नस्मि अस्याः पङ्क्तेः अभिप्रायं। किम् उक्तवान्? संख्यया परिच्छेद्यं संख्येयं भवति। अतः तादृश नाम यस्मिन् सन्दर्भे यत्किमपि यः कोऽपि पदार्थः संख्यया परिच्छेद्यः भवति तादृश संदर्भे सा संख्या संख्येयार्थे प्रयुक्ता वर्तते इत्यर्थः गम्यते। उदाहरणाय अहं वदामि, यत्किमपि उदाहरणं, यथा एकः वृक्षः इति उदाहरणं स्वीकर्तुं शक्यते। तर्हि तत्र संख्यावाचकः शब्दः कः वर्तते? एकः इति। तत् संख्यावाचकेन शब्देन यस्य पदार्थस्य गणना क्रियमाणा वर्तते सः पदार्थः परिच्छेद्यः इत्युच्यते। संख्यया परिच्छेद्यः इत्युच्यते। परिच्छेदिका भवति संख्या, परिच्छेद्यः भवति कश्चन पदार्थः यस्य गणना क्रियमाणा वर्तते। अतः येषां पदार्थानां गणना क्रियते ते पदार्थाः परिच्छेद्याः भवन्ति, अर्थात संख्येयाः भवन्ति। कुतः? संख्यया ते परिच्छिद्यन्ते, अतः संख्येयाः ते पदार्थाः भवन्ति। अतः तत्र उच्यते अत्र संख्या संख्येयार्थे प्रयुक्ता वर्तते। 5 वृक्षाः, 10 पुस्तकानि, 18 नगराणि, 1 दूरवाणीयन्त्रम् इत्यादिषु प्रयोगेषु सर्वत्रापि संख्या संख्येयार्थे प्रयुक्ता वर्तते। कुतः? यथा तया संख्यया कश्चन तत्र पदार्थः परिच्छिद्यमानः वर्तते, नाम तस्य गणना क्रियमाणा वर्तते। अतः संख्यया यस्य पदार्थस्य गणना क्रियते सः पदार्थः संख्येयः इत्युच्यते। तर्हि एकः वृक्षः इत्यत्र संख्येयः कः?
वृक्षः संख्यावाचकः शब्दः कः? एकः। सः संख्यावाचकः शब्दः कस्मिन् अर्थे प्रयुक्तः इति चेत् संख्येयार्थे प्रयुक्तः वर्तते। नाम कस्यचित् संख्येयरूपस्य गणनायै सः शब्दः प्रयुक्तः वर्तते इति कृत्वा सः तत्र एषा संख्या एकः इति, एकः वृक्षः इत्यत्र एकः इति संख्या या वर्तते सा संख्या संख्येये वर्तते इत्यर्थः। सूत्रस्य अस्य सा एव अपेक्षा वर्तते। नाम संख्येये विद्यमाना या संख्या वर्तते सैव तादृशी सा एव संख्या। नाम एकः वृक्षः, द्वौ वृक्षौ, त्रयः वृक्षाः, चत्वारः वृक्षाः, पञ्च बालिकाः, षट् सैनिकाः इत्यादिषु या संख्येये विद्यमाना संख्या या वर्तते तादृशसंख्यया सह एव एते अव्ययादयः समस्यन्ते नान्यथा इत्युच्यते। तर्हि पूर्वपदं तु अत्र अव्ययादिषु किमपि भविष्यति, ये सूत्रे प्रथमान्तत्वेन पठिताः वर्तन्ते। उत्तरपदत्वेन अत्र संख्याशब्दः भविष्यति, परन्तु सः संख्याशब्दः संख्येयः स्यात्। नाम संख्येयार्थे विहितः सः संख्याशब्दः स्यात्। अपि च संख्याशब्दः संख्यार्थे अपि भवति इति मया पूर्वमुक्तं खलु। ग्रन्थकारः वदिष्यति, परन्तु सरलतया अहं बोधयन् अस्मि। ग्रन्थकारोऽपि सरलतया एव वदिष्यति। संख्यार्थे अपि संख्याः वदन्ति, उपयुज्यन्ते। एतावता अस्माभिः ज्ञातं संख्याः संख्येयार्थे उपयुज्यन्ते, यथा एकः वृक्षः, पञ्चबालकाः इत्यादिषु। संख्यार्थे अपि उपयुज्यन्ते। संख्यार्थः नाम संख्यायाः अर्थः संख्यार्थः, संख्येयार्थः नाम संख्येयस्य अर्थः संख्येयार्थः। नाम तत्र परिगण्यमानः पदार्थः यदा संख्यया भवति तदा सा संख्या संख्येये प्रयुक्ता इत्यर्थः। यदा तत्र संख्या संख्यार्थे एव प्रयुक्ता भवति, नाम स्वस्य एव अर्थे प्रयुक्ता भवति, सा संख्या तदा सा संख्या संख्यार्थे प्रयुक्ता वर्तते इत्यर्थः गम्यते। यथा उदाहरणाय वृक्षाणां 20 इति। अत्र संख्या या वर्तते सा संख्यार्थे प्रयुक्ता वर्तते। नाम प्रकृते संख्यावाचकेन शब्देन संख्या एव ज्ञाप्यमाना वर्तते। वृक्षाणां 20 नाम यद्यपि अर्थः आहत्य तस्यापि अयमेव भवति, 20 वृक्षाः इत्यर्थः। परन्तु वाक्य संस्कारद्वारा अथवा वाक्यभेदद्वारा वाक्यशैल्या तत्र वृक्षाणां 20 इति यदा कथयामः तदा 20 इति शब्दः नाम तत्र बोधः प्राधान्येन 20 संख्यायाः जायते। 20 वृक्षाः इति यदा वदामः तदा तत्र संख्येयस्य बोधः प्राधान्येन जायते। अतः संख्येयस्य बोधे सति तत्र 20 वृक्षाः इत्यत्र संख्येयस्य वृक्ष संख्येयरूपाणां वृक्षाणां बोधः जायते इति कृत्वा संख्येये तत्र सा संख्या प्रयुक्ता वर्तते इति कथयामः। वृक्षाणां 20 इत्यादि प्रयोगे 20 इति संख्यायाः बोधः प्राधान्येन जायते इति कृत्वा संख्यार्थसंख्या सा वर्तते, न प्रकृते संख्यार्थे संख्या विहिता वर्तते इति वयं तत्र व्यवहरामः। अतः भेदद्वयं व्याख्यात्रापि वक्ष्यते, परन्तु सद्यः अत्र स्फुटतया सरलतया स्पष्टतया च बुद्धौ स्थापनीयम्। नाम संख्यानां संख्येयार्थत्वं कदा भवति, संख्यानां संख्यार्थत्वं च कदा भवति, किम् उदाहरणं, कीदृशम् उदाहरणं भवति इति। अतः सूत्रे उच्यते नाम संख्या यदि कश्चन संख्यावाचकः शब्दः संख्येये व्यवहृतः भवति अथवा संख्येये प्रयुज्यमानः भवति तदा संख्येयार्थे प्रयुज्यमानः सः संख्यावाचकः शब्दः यः वर्तते तेन तादृशसंख्येये विद्यमानेन संख्यावाचकेन शब्देन अव्ययादयः समस्यन्ते इत्यर्थः।
अतः किं व्याख्यात्रा सः एव विषयः अत्र उक्तः किं नाम संख्येये इत्येतत् संख्यया इत्यत्र अन्वेति अग्रे उक्तवान् संख्यया परिच्छेद्यं संख्येयं भवति इति तस्य च उदाहरणानि अधुना मया स्पष्टीकृतान्येव। अग्रे कथयति तत्रार्थे विद्यमानया संख्यया इति लभ्यते। नाम तत्रार्थे नाम संख्येयार्थे विद्यमाना वर्तते या संख्या तया संख्यया एते अव्ययादयः समस्यन्ते इत्यर्थः गम्यते इत्यर्थः। एवं खलु। अस्तु अग्रे कथयति संख्याशब्दश्चायं न स्वरूपपरः। कदाचित् भवन्तः एतादृशम् अर्थं स्वीकृत्य प्रवृत्तिं न कुर्युः। किं संख्यया नाम संख्या इति शब्दः समस्यते स ख य आ इति स्वरूपपरः शब्दः अत्र उत्तरपदत्वेन भवति तेन सह अव्ययादयः समस्यन्ते इति अर्थः अत्र न स्वीकर्तव्यः। कथयति किन्तु एकादि शतान्तशब्दपरः एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट इत्यादि इत्यतः आरभ्य 98 99 शतम् एतावत् पर्यन्तं याः संख्याः पठ्यन्ते श्रूयन्ते संस्कृते ते अत्र संख्याशब्देन गृह्यन्ते इत्यर्थः। कुतः? व्याख्यानात्। तद्व्याख्यानं किं कथञ्च तत्तु वयं कुर्वन्तः एव स्मः। अतः समग्रं श्रोतव्यं, समग्रं पठनीयं, ततः परं ज्ञास्यते। अस्तु। तदाह किमाह सूत्रार्थम् आह किं संख्येयार्थया संख्यया इति मूले द्रष्टव्यम्। संख्येयार्थया नाम संख्येयार्थे विद्यमाना वर्तते या संख्या तादृश्या संख्यया अग्रे उक्तवान् संख्यया इति उक्तवान् मूले। संख्येयार्थया संख्यया अव्ययादयः समस्यन्ते सः बहुव्रीहिः। सः बहुव्रीहि समासः भवति इत्यर्थः। विकल्पेन समस्यन्ते पक्षे वाक्यमपि भवति यतः महाविभाषा अपि स्मर्तव्या। अस्तु अग्रे कथयति एकादिशब्देन सुबन्तेन इत्यर्थः। नाम तत्र संख्येयार्थया संख्यया अव्ययादयः समस्यन्ते सः बहुव्रीहि इत्युक्तं खलु। तर्हि संख्येयार्थे या संख्या का भवति? एकं द्वे त्रीणि चत्वारि इत्यादि एव भवति खलु। अतः तत् इतोपि स्पष्टीकुर्वन् व्याख्या कथयति एकादिशब्देन सुबन्तेन अव्ययादयः समस्यन्ते इत्यर्थः। परन्तु ते एकादयः संख्यावाचकः शब्दाः संख्येयार्थे एव प्रयुक्ताः भवेयुः, न तु संख्यार्थे प्रयुक्ताः भवेयुः इति सः विषयः बुद्धौ दृढतया स्थापनीयः। अग्रे कथयति अव्ययादयः इति तस्य व्याख्यानं करोति। तद् पदच्छेदादिकम् अस्माभिः दृष्टमेव। अग्रे अयं कथयति अव्यय आसन्न अदूर। अदूर इत्यत्र रेफः सम्यक् कर्तव्यः। पुस्तके किञ्चित् मिस्प्रिण्ट् अस्ति, अहं सम्यक् कुर्वन् अस्मि। अदूर अधिक संख्या एते सुबन्ताः इत्यर्थः। एते समस्यन्ते कैः एकादि संख्यावाचकैः शब्दैः सह इत्यर्थः। कथयति अत्रापि संख्याशब्दः न स्वरूपपरः। अत्रापि नाम कुत्र? नाम द्वितीयं यत् पदं वर्तते सूत्रे, द्वितीयं पदं किं वर्तते ध्यानेन पश्यन्तु। अव्ययासन्नादूराधिकसंख्याः इति वर्तते द्वितीयं पदम्। तर्हि अस्मिन् पदे अपि अस्मिन् समस्तपदे अपि अन्यः यः संख्या इति पदम् आगतम्, अन्यत् अन्तिमं यत् संख्या इति पदम् आगतम्, तेन संख्या इति पदेन अपि संख्या इति शब्दस्य स्वकीयं रूपं न ग्राह्यं। स्वं रूपं शब्दस्य शब्दसंज्ञा इति न अत्र, किन्तु एकादिशब्दपरः एव। नाम सः शब्दः संख्या इति शब्दः एकादिशब्दपरः, नाम तेन अपि एकं द्वे त्रीणि चत्वारि
इत्यादयः संख्याः एव ग्राह्याः इत्यर्थः। अग्रे कथयति अत्र इदम् अवधेयम्। किम् अवधेयम्? तत्र कश्चन विचारः मया उक्तः। नाम संख्याः संख्येये भवन्ति अपि च संख्यार्थे अपि भवन्ति। कश्चन विचारः मया उक्तः, तं विचारं व्याख्याता अपि कथयिष्यति, परन्तु तस्य विचारस्य नितान्तम् अवगमनस्य अपेक्षा वर्तते। यदि सूत्रस्य अर्थः अस्माभिः इतोपि सूक्ष्मतया पूर्णतया च अवगन्तव्यः तर्हि तद् वयम् अग्रिमे पाठे पठिष्यामः। एतावन्तं कृतं विचारं बुद्धौ स्थापयन्तु। अत्रैव वयम् अद्यतनपाठस्य समाप्तिं कुर्मः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। हरिः ओम्।